वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यो नमः। मित्राणि, शुद्धिकौमुदी वर्गे अस्मिन् इदमस्ति तृतीयं सत्रम्। येषां केषामपि एकेपि प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति इति काचित् दूरवाणीसङ्ख्यापि दत्ता आसीत्। केचन प्रश्नान् पृष्टवन्तः सन्ति। यद्यपि सर्वेषां प्रश्नानाम् उत्तरम् अत्र न उच्यते, यदा कदाचित् श्रुतः यः कोऽपि शब्दः तस्य प्रयोगः कथम् इत्यादि तादृशाः प्रश्नाः अत्र न प्रष्टव्याः। तत्तद्दिने यत् पाठितं तत्सम्बन्धे एकेपि प्रश्नाः सन्ति चेत् ते एव प्रश्नाः प्रष्टव्याः, न तु अन्ये प्रश्नाः। तत्र एकः प्रश्नः एवमासीत्, लक्ष्मीः इति शब्दः विसर्गसहितः दर्शितः अस्ति। अधः यद्वाक्यं लिखितम् अस्ति तत्र अतः विसर्गः न श्रूयते एव इति लिखितमस्ति। एषः मुद्रणदोषः वा इति प्रश्नः अस्ति। आम्, एषः मुद्रणदोषः। तशुद्धं तु लक्ष्मीः इत्यत्र विसर्गसहितमेव रूपं प्रयोक्तव्यम्। अन्यः कश्चन प्रश्नः आसीत्, ब्रह्मा, आह्लादः इत्यादिषु एकमेव स्वीकुर्मः। ब्रह्मा इत्यत्र लेखनं तु हकारस्य एव पूर्वं करणीयम् इति उक्तं, किन्तु उच्चारणमपि तथैव करणीयं वा? ब्रह्मा इति करणीयं वा, ब्रह्मा इति करणीयं वा? आह्लादः इति वक्तव्यं वा, आह्लादः इति वक्तव्यं वा इति प्रश्नः कस्यचित् आसीत्। एतस्मिन् विषये मतद्वयमस्ति, सत्यं वक्तव्यं चेत्। प्रामाणिकाः अपि केचन विद्वांसः ब्रह्मा इत्येव वक्तव्यम् इति वदन्ति। अन्ये केचन ब्रह्मा इत्येव वक्तव्यम् इति वदन्ति। एतस्मिन् विषये अयं जनः तु तटस्थः अस्ति। इदमेव इति अहं वक्तुं न शक्नोमि। अतः इदं निवेदनं करोमि, भवतां राज्ये वैदिकाः येन प्रकारेण उच्चारणं कुर्वन्ति तेन प्रकारेण भवन्तः अपि उच्चारणं कुर्वन्तु। अधिकं विवादं न करिष्यामि, अत्रैव उपसंहारं करिष्यामि। ततः अग्रे ह्यः अपि अन्ते किञ्चित् कालं यावत् न श्रुतम् इति आक्षेपः आसीत्। अतः तस्मात् आरभ्य पुनः उच्यते। कोट्यधिपतिः समाप्तः आसीत्, अनन्तरं शृणोति शब्दः स्वीकृतः आसीत्। तत्र प्रथमं शृणोति, षकारः रेफः अनन्तरम् उकारसहितः शृणोति इति शब्दः। अनन्तरं शृणोति, षकारः रेफः अनन्तरं स्वरवर्णः ऋकारः तत्सहितः शृणोति इति। अनन्तरं तु शृणोति, षकारः अनन्तरं स्वरः। अत्रापि द्वितीयस्तम्भे विद्यमानं शृणोति इति शुद्धम्। एतत् सम्बन्धे वाक्यमस्ति, शृणोति इति शुद्धं रूपम्। यद्यपि धातुः श्रु इति, श्रु श्रवणे इति धातुः, तथापि श्रुवः श्रृ च इति सूत्रेण
श्रृ इति आदेशः भवति। कुत्र इति चेत् लडादिषु लकारेषु शपि परे। अतः शृणोति इति शुद्धं रूपम्। वयं दशलकारान् जानीमः एव। तेषु लकारेषु केवलं चतुर्षु लकारेषु एतादृशं रूपं भवति। स्मरणार्थं वदामि, लट् लकारे शृणोति इति रूपं, लोट् लकारे शृणोतु इति रूपं, विधिलिङ् लकारे शृणुयात् इति रूपं, तथैव लङ् लकारे अशृणोत् इति रूपं। सो एतेषु चतुर्षु लकारेषु श्रृ श्रृ इत्यस्य उच्चारणं भवति, स्वरस्य उच्चारणं भवति। एतैः सह शत्रुप्रत्ययः भवति चेत् तस्मिन् अवसरेपि शृण्वन्, तत्रापि ऋकारस्य एव श्रवणं भवति। एतावत् स्मरामः। अतः ग्रन्थकारः लिखति, रेफयुक्तस्य रूपस्य प्रसक्तिः एव नास्ति इत्यतः रेफ उकारयोः नाम शृणोति रेफ ऋकारयोः शृणोति वा लेखनम् अशुद्धम्। तदनन्तरमस्ति श्रुतवान् श्रुतवान् इति रूपद्वयमस्ति। तत्रापि श्रुतवान् इति द्वितीयं रूपं यदस्ति तदेव शुद्धम्। श्रृ इति आदेशः तु शपि एव। श्रुतवान् इत्यत्र क्तवतु प्रत्यये शपः प्रसक्तिः नास्ति। अतः श्रुतवान् इति शुद्धं रूपम्। उकारसहितं श्रुतवान् इति रूपमेव शुद्धमस्ति। पुनः शृण्वन् शृण्वन् एषः विषयः इदमिदानीं मया उक्तः अस्ति। अत्र शत्रुप्रत्ययः अस्ति, तस्मात् कारणात् शृण्वन् इत्येव रूपं भवति। अनन्तरमस्ति श्रुत्वा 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 श्रुत्वा। श्रु धातोः क्त्वा प्रत्यये सति श्रृ इति आदेशः न भवति, शपः प्रसक्तेः अभावात्। अतः श्रुत्वा इत्येव शुद्धं रूपम्। श्रुत्वा उकारघटितं रूपं यदस्ति तदेव शुद्धमस्ति। श्रुत्वा रेफघटितम् उकारघटितं रूपं यदस्ति तदेव शुद्धमस्ति। श्रुत्वा इति रूपम्। तदनन्तरं ग्रहधातुः स्वीकृतः अस्ति। तस्य रूपमस्ति गृह्णन् इति वा गृह्णन् इति वा। पुनः प्रश्नः अस्ति, अत्रापि शुद्धं रूपं तु अस्ति गृह्णन् इत्येव। ग्रह धातोः ग्रह उपादाने इति धातुः। ग्रह धातोः शत्रुप्रत्यये तस्य कित्वात् ग्रहिज्या इत्यादि सूत्रेण संप्रसारणं भवति। तिंशित् सार्वधातुकं सार्वधातुकम् अपित् इत्यादि सूत्राणि अपि अत्र दर्शितानि सन्ति। संप्रसारणे तु रेफस्य ऋकारः। अहमत्र सरलं मार्गं सूचितवान्। यण् भवति, इकः स्थाने यण् भवति इति वयं जानीमः। इ उ रु लृ वर्णानां स्थाने य व र ल वर्णाः भवन्ति इति वयं जानीमः। तदेव यदि प्रातिलोम्येन क्रियते, उल्टा क्रियते, य व र ल वर्णानां स्थाने
इ उ ऋ वर्णाः भवन्ति चेत् तदेव सम्प्रसारणं नाम। अतः तस्मात् कारणात् अत्र गृह्णन्निति रूपं सम्प्रसारणरहितं रेफयुक्तं रूपं गृह्णन्निति तद् असाधु एव। वयं व्याकरणसूत्राणां विषये अत्र बहु चर्चां न कुर्मः। वयं तु प्रयोगम् अनुसरामः। शिष्टाः यस्य प्रयोगं कुर्वन्ति तस्य अनुसरणं कुर्मः इत्येव अस्माकं धारणा। प्रकृतं तु ग्रन्थकारः शिष्टः, सः एवम् आदिशति, वयं तु तथा अनुसरामः इति अहं निवेदनं करोमि। अग्रे अस्ति गृहीतुं ग्रहीतुं। रूपद्वयं दर्शितमस्ति। अत्रापि ग्रहीतुम् इत्येव शुद्धं। किमर्थमिति चेत् ग्रहधातोः तुमुन् प्रत्यये सति न सम्प्रसारणं केनापि सूत्रेण। केनापि सूत्रेण सम्प्रसारणं भवितुं नार्हति। अतः ग्रहीतुम् इत्येव शुद्धं रूपम्। पुनः गृहीतव्यं ग्रहीतव्यम्। अत्रापि ग्रहीतव्यम् इति द्वितीयं रूपं यदस्ति तदेव शुद्धम्। किमर्थम् इति चेत् ग्रहधातोः तव्यत् प्रत्यये सति तव्यति अपि ग्रहधातोः सम्प्रसारणं न भवति। अतः ग्रहीतव्यम् इत्येव रूपं शुद्धम्। अनन्तरमस्ति ग्रहीतवान् गृहीतवान्। रूपद्वयमस्ति। अत्रापि द्वितीयं रूपं गृहीतवान् इत्येतदेव शुद्धं। प्रायः द्वितीये स्तम्भे यानि रूपाणि दर्शितानि सन्ति तानि एव शुद्धानि सन्ति। गृहीतवान् इति किमर्थमिति चेत् अत्र क्तवतु प्रत्ययः अस्ति। ग्रहधातोः क्तवतु प्रत्यये पर्ये क्तवतु प्रत्ययस्य कित्वात् ग्रहिज्य इत्यादि सूत्रेण सम्प्रसारणं भवति। वयमेतावत् स्मरामः, सम्प्रसारणस्य अत्र अवसरः अस्ति, अतः सम्प्रसारणं भवति। सम्प्रसारणं नाम रेफस्य ऋकारः भवति। अतः गृहीतवान् इत्येव शुद्धं रूपम्। अनन्तरमस्ति गृहीष्यति ग्रहीष्यति। लृट् लकारे यद्भवति गृह्णाति इत्यस्य ग्रहीष्यति इति लृट् लकारे रूपं भवति। ग्रहीष्यति इत्यत्र न सम्प्रसारणं। कित्वस्व कित्वस्य ङित्वस्य वा अभावात्। अतः ग्रहीष्यति इति रेफयुक्तं रूपमेव शुद्धम्। वयम् एतावत् स्मरामः, ग्रहीष्यति इत्येव वक्तव्यम्। अनन्तरमेकः शब्दः नाम क्रियापदमस्ति। रुदति रोदति रोदिति। एतेषु त्रिषु रोदिति इत्येव शुद्धम्। सामान्यतः पठति लिखति वदति इव रुदति इत्यपि केचन वदन्ति, किन्तु रुदति इति रूपम् अशुद्धम्। एवमेव रोदति इति रूपमपि अशुद्धं। शुद्धं रूपं तु रोदिति इत्येव। तत्र धातुः अस्ति रुद अश्रुविमोचने इति धातुः। अश्रुविमोचनार्थकस्य रुदधातोः लटि प्रथमैकवचने इट् भवति। रुदादिभ्यः सार्वधातुके
इति सूत्रेण इट् भवति, तस्मात् रोदिति इति रूपम्। इडभावसहितं नाम रोदति इति रूपं वा रुदति इति रूपं वा न प्रयोक्तव्यम्। अतः बालः रोदिति। किन्तु बहुवचने तो बालाः रुदन्ति इत्येव। अतः रोदिति एकवचने, रुदन्ति बहुवचने, एतद् स्मरणीयम् अस्माभिः। अनन्तरमस्ति आपृच्छनम् आप्रच्छनम्। तदा तदा वयम् एतस्य शब्दस्य उपयोगं कुर्मः। कश्चन शिक्षकः अस्ति विद्यालये, सः सेवातः निवृत्तः भविष्यति। तस्मिन् दिने तस्य निमित्तं कार्यक्रमं वयम् आयोजयामः। स च कार्यक्रमः आपृच्छनकार्यक्रमः वा आप्रच्छनकार्यक्रमः वा? अत्रापि शुद्धं रूपमस्ति आप्रच्छनम्। आप्रच्छनकार्यक्रमः एव। प्रच्छ नीप्सायाम् इति धातुः। अतः नीप्सार्थकस्य प्रच्छ धातोः ल्युटि न सम्प्रसारणम्। आप्रच्छनम् इति यदस्ति एतत् ल्युटु प्रत्ययान्तं रूपमस्ति, अतः तत्र सम्प्रसारणस्य प्रसक्तिः नास्ति। अतः आप्रच्छनम् इति रूपमेव शुद्धम्। अतः वयं प्रसङ्गः आगतः चेत् आप्रच्छनकार्यक्रमम् आयोजयामः। अनन्तरमस्ति बद्धव्यं बन्धव्यम्। तव्यत् प्रत्ययान्तं रूपं। धातुः कः इति चेत् बन्धधातुः। बन्धधातुः नकारसहितः एव बन्धधातुः। नकारः अस्ति। तव्यति नकारलोपः न भवति। अतः बन्धव्यम् इति रूपमेव शुद्धम्। किन्तु कदाचित् अज्ञानात् वा अनवधानात् वा बहवः वयं बद्धव्यम् इति वदामः। अतः एव स्मर्यते बन्धव्यम् इति शुद्धं रूपम्। तस्यैव तुमुन् प्रत्यये सति बद्धुम् इति वा बन्धुम् इति वा प्रश्नः। उत्तरं तु बन्धुम् इति नकारसहितं रूपमेव शुद्धम्। नकारसहितस्य बन्धधातोः तुमुनि नकारलोपः न भवति। अतः बन्धुम् इत्येव शुद्धम् इति ग्रन्थकारस्य वचनम्। अनन्तरं रूपद्वयमस्ति लिखिष्यति मिलिष्यति। साधारणदोषस्य संभावना अत्र अस्ति। लिखति इत्यस्य भविष्यत्काले लृट्लकाररूपं बहवः वयं लिखिष्यति इति वदामः। किन्तु शुद्धं रूपमस्ति लेखिष्यति इति रूपम्। लेखिष्यति इत्येव प्रयोक्तव्यम्। लिखधातोः लृटि पुगन्तलघुपदस्य इति सूत्रेण गुणः स्यातेव लघुपदत्वात्। एतावत् स्मरामः वयं। लिख इति भवति, गुणः भवति, लेख इति रूपं भवति। तस्मात् कारणात् लेखिष्यति इति शुद्धं रूपम्। एषा एव गतिः मिलधातोरपि। मिलधातोः लृटि लघुपदं निमित्तीकृत्य गुणः स्यादेव। तदा मेलिष्यति इति रूपम्। वयं क्रमशः लृट्लकारस्य रूपाणि वदन्तः गच्छामः। गमिष्यति, पठिष्यति, वदिष्यति,
हसिष्यते, मध्ये लिखति इति वदामश्चेत् सर्वेपि लिखिष्यति इति वदन्ति एव, किन्तु लेखिष्यति मेलिष्यति अनयोः विषये किञ्चित् अधिकम् अवधानं कर्तव्यम्। अनन्तरं तु रूपमस्ति सुधामः सुदामा। शब्दद्वयं दर्शितमस्ति, रूपद्वयं दर्शितमस्ति। अनयोर्मध्ये सुदामा इति द्वितीयं रूपमेव शुद्धमस्ति। प्रथमं ग्रन्थकारः यद् लिखितवान् अस्ति तत् पठामः। कुचेलापरपर्यायः नाम यस्य कुचेलः इति अपरं नाम अस्ति सः कुचेलापरपर्यायः सुदामशब्दः नकारान्तः। प्रातिपदिकं तु अस्ति सुदामन् इति प्रातिपदिकम् अस्ति। दकारश्च अल्पप्राणः, सुधामः न सुदाम, अल्पप्राणः। नकारान्तत्वात् प्रथमैकवचने सुदामा इति रूपम्। तत्र विसर्गस्य श्रवणं नास्ति। सुष्ठु ददाति इति सुदामा। अतः श्रीकृष्णः मित्रस्य नाम सुदामा इत्येव वदेत्। प्रायः स तथैव वदति स्म। पुनः तर्हि धामशब्दः नास्ति वा इति पृच्छामश्चेत् धामशब्दस्तु अस्ति एव। धाम नाम धाम सद्म निकेतनम्, गृहम् इत्यर्थे धामशब्दः अस्ति एव। यदि कस्यचित् शोभनं धाम अस्ति, सुधाम अस्ति चेत् सः कः भवितुमर्हति? सः कदाचित् सुधामा भवितुमर्हति। किन्तु कृष्णस्य मित्रं तु सुदामा एव। एतावत् स्मरामः। अनन्तरः शब्दः अस्ति भानुमतिः भानुमती। अनयोर्मध्ये भानुमती इति द्वितीयं रूपं शुद्धमस्ति। भानवः अस्य सन्ति इति विग्रहे भानुमानिते पदं सिद्ध्यति। सूर्यस्य भानुमान् इति शब्दः अस्ति। तत्र भानुशब्दस्य किरणः इत्यर्थः। भानवः अस्य सन्ति इति भानुमान् इति पदं। तस्य स्त्रीत्वविवक्षायां भानुमती इति रूपम्। उगितश्च इति सूत्रेण नीप् प्रत्ययः भवति। अतः ईकारान्तता भानुमती इति, भानुमतिः इति इकारान्तत्वं नास्ति। भानुमती इति शुद्धं रूपम्। किन्तु सुमती सुमतिः, अनयोर्मध्ये तु सुमतिः इत्येव शुद्धम्। शोभना मतिः यस्याः सा सुमतिः। एषः न मतुबन्तः। मतुबर्थकः प्रत्ययः अत्र नास्ति। अतः न ङीप्। भानुमती इत्यत्रापि मती इति आनुपूर्वी इति दृश्यते। अत्रापि सा एव आनुपूर्वी। किन्तु तत्र मतुबन्तता, अत्र मतिशब्दः चेति भेदः स्फुटः अस्ति। अत्र तु मतिशब्दः। अतः सुमतिः इति इकारान्तं रूपम्। शोभना मतिः यस्याः सा सुमतिः। इदं स्मारयितुम् इच्छामि। यदि कश्चन पुरुषः अस्ति, तस्यापि बुद्धिः शोभना अस्ति चेत् सः पुरुषः अपि सुमतिः एव। स्मरामः पञ्चतन्त्रे अमरसिंहस्य मन्त्रिषु सुमतिनामकः अपि कश्चन मन्त्री आसीत्।
सुमति नामकः मन्त्री, सुमतिः नाम मन्त्री एवम् उवाच इति भवति। अतः पुल्लिङ्गेऽपि सुमतिः इति रूपं भवति, स्त्रीलिङ्गेऽपि सुमतिः इति रूपं भवति। सामान्यः वयम् एतावद् अवगच्छेम। स्त्रीलिङ्गशब्दश्चेत् मतिशब्दः यथा भवति तथैव रूपाणि, सुमतिः, मती, मतयः तद्वत्। सुमतिः इति पुल्लिङ्गशब्दः चेत् हरिशब्दः यथा अस्ति तथा रूपाणि भवन्ति। अनन्तरमस्ति मण्डली इति, मण्डली इति। मण्डली इति लकारान्तसहितं रूपं बहवः वयम् उच्चारयामः, लिखामः अपि। अस्य कारणं तु प्रायः अस्माकं मातृभाषासु लकारसहितस्य रूपस्य प्रयोगः भवति। मण्डली इत्यत्र लकारः एव, न तु लकारः। प्रादेशिकभाषायां लकारश्रवणं स्यात् बहुधा, निश्चयेन बहुधा श्रूयते एव। मराठी मण्डल इति श्रूयते, एवमेव कन्नडजनानामपि मण्डलं भवितुमर्हति, बहुत्र श्रूयते एतत्। किन्तु शुद्धं रूपं तु मण्डलम् इत्येव, मण्डली इति रूपमेव। किन्तु संस्कृते तु लकारः एव। तर्हि लकारः संस्कृते नास्त्येव इति पृच्छन्ति चेत् अस्ति, किन्तु प्रायः तस्य प्रयोगः वेदे एव। अग्निमीळे पुरोहितम् इत्यादिषु लकारस्य प्रयोगः अस्ति, किन्तु स च वैदिकः प्रयोगः। सामान्यव्यवहारे लोके तु लकारस्य प्रयोगः क्रियते। अतः मण्डली इति प्रयोगः कर्तव्यः। अनन्तरं मण्टपः, मण्डपः। अनयोर्मध्ये मण्डपः इति द्वितीयं रूपमेव शुद्धम्। कोशकाराः तस्य विविधान् व्युत्पत्तिप्रदर्शनप्रकारान् दर्शितवन्तः मण्डपशब्दस्य। किन्तु टवर्गप्रथमयुक्तस्य मण्टपशब्दस्य व्युत्पत्तिः केनापि कोशकारेण न दर्शिता अस्ति। शिष्टप्रयोगाः सर्वेपि टवर्गतृतीययुक्ताः मण्डप इत्याकारकाः एव सन्ति। अतः वयमपि मण्डपः इत्येव वदेम। मातृभाषायां मण्टपः इति उच्येत कदाचित्। अनन्तरमस्ति सङ्घटनं, सङ्घटनं, सङ्घटनम्। अत्र सङ्घटनम् इति शुद्धम्। सङ्घटनम् इत्यत्र सम् इति उपसर्गः, चेष्टार्थकः घटधातुः, घटचेष्टायाम् इति धातुः। घटधातुः कवर्ग चतुर्थादिः, क ख ग घ, चतुर्थः यः गकारः अस्ति घकारादिः अस्ति, न तु कवर्ग तृतीयादिः। तथैव तत्रत्यः टकारः टवर्ग प्रथमः, सङ्घटनं, न तु टकार द्वितीयः, टवर्ग द्वितीयः। हिंदी भाषायां सङ्घटनम् इत्येतस्य रूपस्य प्रयोगः क्रियते। हिंदी भाषायां क्रियतां नाम तद्विषये वयम् आक्षेपं न कुर्मः, किन्तु संस्कृते तु तत् अशुद्धम्। अतः धात्वादिज्ञानतः एव शुद्धरूपस्य ज्ञानं भवितुमर्हति। अस्माकं धातोः ज्ञानमस्ति, घटचेष्टायामिति धातुः अस्ति, अतः सङ्घटनम् इत्येव रूपं संस्कृते शुद्धम् इति वयम् अवगच्छामः। अनन्तरः शब्दः अस्ति सन्मानः। शुद्धं रूपं दर्शितमस्ति सम्मानः अथवा सम्मानः। अत्रापि
सम् उपसर्गपूर्वकः मानः इति शब्दः। सम्मानः, सम् इति उपसर्गः अत्र। न अहं तथा न वदामि, तत्र सतां मानः सन्मानः इति वक्तुम् इच्छामि इति कश्चन वदति चेत्, यदि च सतः नाम सत्पुरुषस्य मानः इति अर्थः उच्यते, तर्हि सन्मानः इति रूपं तु स्यात्, भवितुमर्हति। अतः सन्मानः इति रूपं न सिद्ध्यति एव इति न वदामः, तद्रूपमपि भवितुम् अर्हति। तो कस्मिन् अर्थे? सत्पुरुषस्य मानः इत्यर्थे सन्मानः इत्यपि प्रयोक्तुं शक्यते। किन्तु वयं सामान्यतः किं कुर्मः इति चेत्, अस्य महोदयस्य सम्मानं कुर्मः, सम्मानं तथा वदेम, तस्मिन् अर्थे तु सन्मानं कुर्मः इति प्रयोगः न करणीयः। अतः सम्मानः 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 इति प्रयोगः एव वरम् अस्ति। अग्रिमः शब्दः अस्ति मध्यन्तरं मध्यान्तरं। रूपद्वयं दर्शितमस्ति। अहं स्मरामि, अस्माकं राज्ये चलच्चित्रप्रदर्शनं, चित्रपटानां प्रदर्शनं यदा भवति, मध्ये विरामः दीयते, तदा मध्यन्तरम् इति प्रदर्शयन्ति। किन्तु शुद्धं रूपं तु अस्ति मध्यान्तरम्। मध्य अन्तरम् अनयोः योगे सवर्णदीर्घे मध्यान्तरम् इति स्यात्। पररूपसन्धेः नात्र अवकाशः। शकन्ध्वादिगणे तस्य अपाठात्। शकन्ध्वादिगणेषु यदि पठितं स्यात्, शकानामन्धुः शकन्धुः, कर्कानामन्धुः कर्कन्धुः, तथैव मध्य अन्तरं मध्यन्तरम् इति भवेत् कदाचित्, किन्तु तथा नास्ति। तावता तत् रूपं संस्कृतभाषायां शुद्धं भवितुं नार्हति। प्रकृतिप्रत्ययविवेकः संध्यादिप्रक्रिया च संस्कृतभाषायां द्रष्टव्यः एव। इत्येतावदुक्त्वा अद्यतनं पाठं समापयामि। नमो नमः।